अथ त्रयोविंशोऽध्यायः। हरिः ओम्। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत्। सदाधार पृथिवीन्द्यामुते माङ्कस्मै देवाय हविषाविधेम। उपयाम गृहीतोऽसि प्रजापतये त्वा दुष्टं गृह्णाम्येष तेजोनिः सूर्यस्ते महिमा। जस्ते हंसं वत्सरे महिमा संबभूव जस्ते भायावन्तरिक्षे महिमा संबभूव जस्ते दिवि सूर्ये महिमा संबभूव तस्मै ते महिम्ने प्रजापतये स्वाहा देवेभ्यः। जः प्राणतो निमिखतो महित्वैक इद्राजा जगतो बभूव। ज ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषाविधेम। उपयाम गृहीतोऽसि प्रजापतये त्वा दुष्टं गृह्णाम्येष तेजोनिश्चन्द्रमास्ते महिमा। जस्ते रात्रौ संवत्सरे महिमा संबभूव जस्ते पृथिव्यामग्नौ महिमा संबभूव जस्ते नक्षत्रेषु चन्द्रमसि महिमा संबभूव तस्मै ते महिम्ने प्रजापतये देवेभ्यः स्वाहा। जुञ्जन्ति वृद्धमरुखं चरन्तं परितस्तुखः रोचन्ते रोचनादिवि। जुञ्जन्त्यस्य काम्या हरिविपक्षसारथे शोणादृष्णुन्द्रेवाहसाम्। जद्वातो अपो अगनीगन् प्रियामिन्द्रस्य तन्वम्। एतद्गुस्तोतरनेन पधा पुनर्श्वमावर्तयासि नः। वसवस्त्वञ्जन्तु गायत्रेणच्छन्दसा रुद्रास्त्वञ्जन्तु त्रष्टुभेन छन्दसा दित्यास्त्वञ्जन्तु जागतेन छन्दसा। भूर्भुवः स्वर्लाजीन्छाचीन्यव्ये गव्य एतदन्नं तदेवा एतदन्नमद्य प्रजापते। कः स्विदेकाकी चरति क उस्विज्जायते पुनः। किग्स्विद्धिमस्य भेखजं किं वा वपनं महत। सूर्य एकाकी चरति चन्द्रमा जायते पुनः। अग्निरेहिमस्य भेखजं भूमिरावपनं महत। कास्विदासीत् पूर्वचित्तिः किग्स्विदासीद् बृहद्वयः। कास्विदासीत् पिलिप्पिला कास्विदासीत् पिशङ्गिला। द्यौरासीत् पूर्वचित्तिरश्व आसीद् बृहद्वयः। अविरासीत् पिलिप्पिला रात्रिरासीत् पिशङ्गिला। वायुष्ट्वा पचतैरवद्वसितग्रीवश्चागैर्न्यग्रोधश्चमसैः षल्मलिर्वृद्ध्या। एकस्य रात्यो वृखा पड्भिश्चतुर्भिरेदगन् ब्रह्मा कृष्णश्च नोऽवतु नमोऽग्नये। सग्गूषितो रश्मिना रथः सग्गूषितो रश्मिना हयः। सग्गूषितो अप्स्वप्सुजा ब्रह्मा सोमपुरो गवः। स्वयं भाजिंस्तन्वं कल्पयस्व स्वयं जजस्व स्वयं जुषस्व। महिमा तेन्येन न सन्नशे न वा उ एतन्म्रियसे न रिक्ष्यसि देवां इदेखि पथिभिः सुगेभिः। जतरासते सुकृतो जतरते जयुस्तत्रत्वा देवः सविता दधातु। अग्निः पशुरासीत्तेनायजन्त स एतल्लोकमजयद्यस्मिन्नग्निः स ते लोको भविष्यति तञ्जेक्ष्यसि पिबैता अपः। वायुः पशुरासीत्तेनायजन्त स एतल्लोकमजयद्यस्मिन् वायुः स ते लोको भविष्यति तञ्जेक्ष्यसि पिबैता अपः। सूर्यः पशुरासीत्तेनायजन्त स एतल्लोकमजयद्यस्मिन् सूर्यः स ते लोको भविष्यति तञ्जेक्ष्यसि पिबैता अपः। प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा। अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन। सस्त्यश्वकः सुबदरिकाङ्कां पीलवासिनीम्।
गणानान्त्वा गणपतिगुहवामहे प्रियाणान्त्वा प्रियपतिगुहवामहे निधीनान्त्वा निधिपतिगुहवामहे वसो मम आहमजानि गर्भधमत्वमजासि गर्भधम्म ता उभौ चतुरः पदः सम्प्रसारयाव स्वर्गे लोके प्रोन्नुबाधं वृखभाजीरेतो धारेतो दधातु उत्सक्त्या अवगुदन्धे हि समञ्जिञ्चारया बृहन्न जस्त्रीणां जीवभोजनः जकासकौ शकुन्तिका हलगिति वञ्चति आहन्ति गभे पशो निगलगलीति धारका जकोसकौ शकुन्तक आहलगिति वञ्चति विवक्षत इव ते मुखमध्वर्जो मानस्त्वमभिभाखथाः माता च ते पिता च ते ग्रं वृक्षस्य रोहदः प्रतिलामीति ते पिता गभे मुष्टिमतगूसयद माता च ते पिता च ते वृक्षस्य क्रीडतः विवक्षत इव ते मुखं ब्रह्मन्मत्वं भदो बहु ऊर्ध्वामेनामुच्छ्रापय गिरौ भारगुहरन्निव अथास्यै मध्यमे ददाग्गुषीते भाते पुनन्निव ऊर्ध्वमेनमुच्छ्रयताद्गिरौ भारगुहरन्निव अधास्य मध्यमे जतुषीते भाते पुनन्निव जदस्या अग्गुः भेद्याः कृदुस्थूलमुपातसत मुक्काविदस्या एजतो गोषफे शकुलाविव जद्देवासो ललामगुं प्रविष्टिमिनमाविखुः सख्नादे दृश्यते नारी सत्यस्याक्षि भुवो जधा जद्धरिणो जवमत्तिन पुष्टं पशुमन्यते शूद्रा जदर्जजारा न पोखाय धनायति जद्धरिणो जवमत्तिन पुष्टं बहुमन्यते शूद्रो जदर्जायै जारो न पोखमनुमन्यते दधिक्राव्णो अकारिखं जिष्णो ऋषभस्य वाजिनः सुरभिनो मुखाकर्त्रण आयुगुखितारिखत गायत्री तृष्टुब्जागत्यनुष्टुप्पङ्क्त्या सह बृहत्तिष्णिहा ककुप्सूचिभिः शम्यन्तु त्वां द्विपदाजाश्चतुपदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वां महानाम्न्यो रेवत्यो विश्वा आशाः प्रभुवरिः मयि गीर्विद्युतो वाचः सूचिभिः शम्यन्तु त्वां नार्जस्ते पत्न्यो लोमविचिन्वन्तु मनीखया देवानां पत्न्यो दिशः सूचिभिः शम्यन्तु त्वां रजता हरिणीः सीसाजुजो जुज्यन्ते कर्मभिः अश्वस्य भाजिनस्त्वचि सीमाः शम्यन्तु शम्यन्तीः कुविदङ्गजवमन्दो जवञ्च्यधादन्त्यनुपूर्वं वियूय इहे हैखं कृणुहि भोजनानि जे बर्हिखो नम उक्तिं जजन्ति कस्त्वाच्छति कस्त्वाभ्यशास्ति कस्ते गात्राणि शम्यति क उते शमिता कविः ऋतवस्तरेतुधा प्रभशमितारो विशासतु संवत्सरस्य तेजसा शमीभिः शम्यन्तु त्वाम् अर्धमासाः परुगुखिते मासा अच्छन्तु शम्यन्तः अहोरात्राणि मरुतो विलिष्टगुसूदयन्तु ते दैव्या अध्वर्जवस्त्वाच्छन्तु विचशासतु गात्राणि प्रभशस्ते सीमाः कृण्वन्तु शम्यन्तीः द्यौस्ते पृथिव्यन्तरिक्षं वायुश्छिद्रं प्रेणातु ते सूर्यस्ते नक्षत्रैः सह लोकं कृणोतु साधुयां शन्ते परेभ्यो गात्रेभ्यः शमस्त्ववरेभ्यः शमस्तभ्यो मज्जभ्यः शंवस्तु तन्वै तव कः स्विदेकाकी चरति क उस्विज्जायते पुनः किग्गुस्विद्धिमसि अभेखजं किं वा वपनं महत
सूर्य एकाकी चरति चन्द्रमा जायते पुनः अग्निरेहिमस्य भेखजं भूमिरावपनं महत् किग्गुत्स्वित् सूर्यसमं ज्योतिः किग्गु समुद्रसमग्गुसरः किग्गुस्वित् पृथिव्यैर्वरेखीयः कस्य मात्रा न विद्यते ब्रह्म सूर्यसमं ज्योतिर्द्यौः समुद्रसमग्गुसरः इन्द्रः पृथिव्यैर्वरेखीयान् गोस्तु मात्रा न विद्यते पृच्छामि त्वाचितये देवसखजदित्वमत्र मनसा जगन्ध जेखुविष्णुस्त्रिखुपदेख्वेष्टस्ते खुविश्वं भुवनमाविवेशा अपि ते खुत्रिखुपदेख्वस्मि जेखुविश्वं भुवनमाविवेश सद्यः पृज्येमि पृथिवीमुतद्यामेकेनाङ्गेन दिवो अस्य पृष्ठम् केऽख्वन्तः पुरुष आविवेशकान्यन्तः पुरुखे अर्पितानि एतद्ब्रह्मन्नुपवलेहामसित्वा किग्गुस्विन्नः प्रतिवोचास्यतर पञ्चस्वन्तः पुरुष आविवेशतान्यन्तः पुरुखे अर्पितानि एतद्वात्र प्रतिमन्वानो अस्मिन् मायया भवस्युत्तरो मद कास्विदासीत् पूर्वचित्तिः किग्गुस्विदासीद् बृहद्वयः कास्विदासीत् पिलिप्पिला कास्विदासीत् पिशङ्गिला द्यौरासीत् पूर्वचित्तिरश्व आसीद् बृहद्वयः अविरासीत् पिलिप्पिला रात्रिरासीत् पिशङ्गिला का ईमरे पिशङ्गिला का ईङ्कुरु पिशङ्गिला क ईमास्कन्दमरेखति क ईं पन्थां विसर्पति अजारे पिशङ्गिलाश्वावित्कुरु पिशङ्गिला शश आस्कन्दमरेखत्य हि पन्थां विसर्पति कत्यस्य विष्ठाः कत्यक्षराणि कति होमासः कतिधा समिद्धः जद्दस्य तवा विदधा पृच्छमत्र कति होतारऋतुषो जजन्ति खडस्य विष्ठाः शतमक्षराण्यशीतिरे होमाः समिधोह तिस्रः जद्दस्य ते विदधा प्रब्रवीमि सप्तहोतारऋतुषो जजन्ति को अस्य वेद भुवनस्य नाभिं कोऽद्यावा पृथिवी अन्तरिक्षम् कः सूर्यस्य वेद बृहतो जनित्रं को वेद चन्द्रमसञ्जतो जाः वेदाहमस्य भुवनस्य नाभिं वेदद्यावा पृथिवी अन्तरिक्षम् वेद सूर्यस्य बृहतो जनित्रमधो वेद चन्द्रमसञ्जतो जाः पृच्छामि त्वा परमन्तं पृथिव्याः पृच्छामि यत्र भुवनस्य नाभिः पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाचः परमं व्योम इयं वेदिः परो अन्तः पृथिव्या अयं जज्ञो भुवनस्य नाभिः अयग्गु सोमो वृष्णो अश्वस्य रेतो ब्रह्मायं वाचः परमं व्योम सुभुः स्वयंभुः प्रथमोऽन्तर्महत्यर्णवे दधेह गर्भमृत्वियञ्जतो जातः प्रजापतिः होता चक्षुप्रजापतिग्गु सोमस्य महिम्नः जुखतां पिबतु सोमग्गुहोतर्जज प्रजापतेन त्वदेतान्यन्यो विश्वारूपाणि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्स्याम पतयोरयीणाम् हरिः ॐ अश्वस्तु परः।